अभिवादये अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मू वर्या अद्य गोरखपुरे महायोगी गुरु गोरखनाथ आयुष विश्वविद्यालयं समुद्घाटयेत्। सभागृहस्य आकादेमिक भवनस्य पञ्चकर्मकेन्द्रस्य चापि कुर्यात् उद्घाटनं। बालिका छात्रावासस्यपि आधारशिलां स्थापयेत् असौ। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराष्ट्रमुख्यालये प्रदर्शन्याः कृतवान् शुभारम्भम्। आतङ्कवादस्य सम्भावितैः सर्वस्वरूपैः सह योद्धुं ख्यापिता प्रतिबद्धता। क्वाड समूहवर्तिनि उपवेशने भवेत् असौ सम्मिलितः। भारतस्य अन्तिमः आयातितः INS तमाल इत्याख्यः योद्धृपोतः अद्य भारतीयनौसेनायां भवेत् सम्मिलितः। रशिया देशस्य कैलिनिनग्राड इत्यत्र भवेत् समारोहः। दिल्ल्याम् अद्य प्रभृति 10 वर्षपुरातनानि डीजल इति इन्धनेन सञ्चाल्यमानानि अथ 15 वर्षपुरातनानि पेट्रोल इन्धनेन सञ्चाल्यमानानि वाहनानि न प्राप्नुयुः इन्धनम्। AI इति कृत्रिममेधादृश्याङ्ककैः भवेत् वाहनानां चिह्नीकरणम्। उत्तराखण्ड हिमाचल प्रदेशयोः वृष्टिः अपेक्षया किञ्चित् न्यूना भवेत्। बिहारोत्तर प्रदेश पंजाब हरियाणा राज्यानि समेत्य अन्य राज्येषु तु अतिवृष्टेः अस्ति सम्भावना। राष्ट्रपतिपदासीना द्रौपदी मुर्मू वर्या बरेली जनपदस्य इज्जत नगरे भारतीय पशुचिकित्सानुसन्धान संस्थानस्य 11 दीक्षान्त समारोहे ह्यः सम्मिलिता अभवत्। तावत् असौ तत्र समागतेभ्यः अनेकेभ्यः छात्रेभ्यः उपाधिं दत्त्वा तेषां सम्माननं कृतवती। एतस्मिन् अवसरे उत्तरप्रदेशस्य राज्यपालपदासीना आनन्दीबेन पटेल वर्या, झारखण्डराज्यस्य राज्यपालः सन्तोष गंगवारः, उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः, कृषिमंत्री शिवराज सिंह चौहानः अन्ये च गणमान्याः सम्मिलिताः समभवन्। राष्ट्रपतिपदासीना समारोहे सम्बोधितवती यत् प्रौद्योगिक्याः प्रयोगेण पशुपालने क्रान्तिकारिणं परिवर्तनम् आनेतुं शक्नुमः वयम् इति। टेक्नोलॉजी के प्रयोग से देश भर के पशु चिकित्साओं को सशक्त बनाया जा सकता है। जीनोम एडिटिंग, एम्ब्रॉय ट्रांसफर टेक्नोलॉजीज, आर्टिफिशियल इंटेलिजेंस, बिग डेटा एनालिटिक्स जैसे टेक्नोलॉजी की प्रयोग से इस क्षेत्रों में क्रांतिकारी बदलाव ला जा सकते। IVRI जैसे संस्थानों को पशु रोगों के निदान और उनको पोषण उपलब्ध कराने में स्वदेशी और सस्ते उपाय ढूंढने चाहिए, क्योंकि सब एफोर्डेबल हो, चिकित्सा सबको मिल सके। साथ ही उन दवाओं के विकल्प भी तलाशने चाहिए जिनके साइड इफेक्ट्स न केवल पशुओं के बल्कि मनुष्य और पर्यावरण को भी प्रभावित करते रहे। तत्रैव केन्द्रीय कृषिमंत्री शिवराज सिंह चौहानः प्रतिपादितवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रतिबद्धता विकसितभारतस्य निर्माणार्थमस्ति। तावत् विकसितभारतस्य निर्माणक्रमे विकसितकृष्या सम्बद्धकृषकैः च सह पशुपालनस्य विकासः अपि अत्यावश्यकः अस्ति। प्रवासक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मू वर्या तावत् अद्य गोरखपुरे महायोगी गुरु गोरखनाथ आयुष विश्वविद्यालयं समुद्घाटयेत्। एतेन सहैव राष्ट्रपतिवर्या सभागृहस्य आकादेमिक भवनस्य पञ्चकर्मकेन्द्रस्यापि उद्घाटनं कुर्यात्। बालिका छात्रावासस्य च आधारशिलाम् अपि असौ तत्र स्थापयेत्। राजस्थान राज्यस्य जयपुर नगरस्थिते कॉन्स्टिट्यूशन क्लब इत्यत्र राजस्थान प्रगतिशील मंचेन पूर्वविधायकेभ्यः सम्मान समारोहः समायोजितः। एतस्मिन् कार्यक्रमे उपराष्ट्रपतिः जगदीप धनखडवर्यः मुख्य अतिथिरूपेण सहभागितां कृतवान्। एतेन सह राज्यपालः हरिभाऊ बागडे इत्येषः, विधानसभाध्यक्षः वासुदेव देवनानी, नेतृप्रतिपक्षः टीकाराम जूली अन्ये च नेतारः तत्र सहभागितां कृतवन्तः। तत्र उपराष्ट्रपतिः आतंकवाद विरुद्धं स्वीयं कथनम् उपस्थापितवान् आसीत्।
विदेशमन्त्री डॉक्टर एस् जयशङ्करः संयुक्तराज्य अमेरिकादेशस्य यात्रायामस्ति। तत्र विदेशमन्त्री क्वाड इत्येतस्य समूहस्य विदेशमन्त्रिभिः समं मन्त्रणां समाचरिष्यति। स्वप्रवासावधौ डॉक्टर एस् जयशङ्करः संयुक्तराष्ट्रमुख्यालये प्रदर्शनीम् उद्घाटितवान्। अत्रावधौ विदेशमन्त्री आतङ्कवादस्य सर्वाणि रूपाणि निन्दितवान्। अथ असौ संयुक्तराष्ट्रसुरक्षापरिषदा कृतायाः पहलगामातङ्क्याक्रमणस्य निन्दायाः प्रशंसां कृतवान्। भारतस्य अन्तिमः आयातितः INS तमाल इत्याख्यः योद्धृपोतः अद्य भारतीयनौसेनायां सम्मिलितः भवेत्। सम्बद्धसमारोहः एषः रशियादेशस्य कैलिनिनग्रेड इत्यत्र भवेत्। दिल्ल्याम् अद्यारभ्य 10 वर्षेभ्यः पुरातनेभ्यः डीजलेन्धनवाहनेभ्यः अथ च 15 वर्षेभ्यः पुरातन पेट्रोलेन्धनवाहनेभ्यः इन्धनं नैव प्रदास्यते। अयं पदक्षेपः राजधान्यां प्रवर्धमानं वायुप्रदूषणमालक्ष्य गृहीतः अस्ति। एतदर्थं परिवहनविभागेन दिल्ल्यारक्षिबलेन यातायातारक्षिबलेन च सह मिलित्वा अभिचिह्नितेषु 350 संख्याकेषु पेट्रोलेन्धनविक्रयस्थानेषु आरक्षिकर्मिणः नियुक्ताः सन्ति। नेपालदेशस्य विश्वसंस्कृतसम्मेलनावधौ देशविदेशेभ्यः शोधार्थिनः सहभागितां कृतवन्तः। एतैः संस्कृतानुरागिभिः शोधार्थिभिः समं संवादं साधितवान् डीडी न्यूज़ वाहिन्याः वार्ताहरः डॉक्टर नारायणदत्तमिश्रः। नेपाले समायोज्यमाने विश्वसंस्कृतसम्मेलने वस्तुतः भारतीयाः वैदेशिकाः च संस्कृतानुरागिणः नाम दृश्यमानाः सन्ति। तत्र शोधपत्रप्रस्तुत्यादिकं ते कुर्वन्तः सन्ति। नमस्तेस्तु महामाये श्रीपीठे सूरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते। I study Indian philosophy and philology already 5 years. Also, I am studying Tamil language. My specification is Chitrakavya and different intellectual quests of ancient India, like Magic Square or Palindrome poetry. Also, I study astrology, Jyotish and Vastu. मैं मॉस्को में मेरे विश्वविद्यालय में हायर स्कूल ऑफ इकोनॉमिक्स तो संस्कृत और हिंदी पढ़ी। हाँ, इसलिए मुझे ये तो बहुत मज़ेदार एक्सपीरियंस रहा। मेरा वत्सराज तो प्ले राइट बहुत पसंद है। भारतीय साहित्य भी कालिदास है या भान है। तावत् भारतीयाः अपि ये पारम्परिकाः सन्ति नाम पारम्परिकछात्राः पारम्परिकप्राध्यापकाः वा तेपि अत्र विशेषतः नाम अत्र उपस्थिताः। अहं ज्ञातुकामः यत् नाम इदानीं भवती शोधच्छात्रा तत्र जाता अस्ति। तर्हि कः विषयः अत्र चितः शोधपत्रप्रस्तुत्यर्थं? मम शोधविषयः अस्ति मधुमेहस्य वैकल्पिकचिकित्सा। तत्र वैकल्पिकचिकित्सासु योग इत्यस्य स्पष्टीकृतं तत्र कथं योगाभ्यासेन मधुमेहस्य निवारणं भवितुं शक्यते। योगग्रन्थेषु योगदर्शनेषु अपि च हठ प्रदीपिका घिरणसंहिता इत्यादिषु अपि च चरकसंहितायाम् इत्यादिषु ग्रन्थेषु योगस्य आयुर्वेदस्य च वर्णनं वर्तते। मधुमेहस्य इत्यस्य प्रमेहि इति नाम्ना तत्र वर्णनमस्ति। रामस्य काले यः स्थितिः आसीत्, राज्यव्यवस्था कीदृशी आसीत्, स्वास्थ्यव्यवस्था कीदृशी आसीत्, चिकित्साव्यवस्था तत्र कीदृशी आसीत्, तत्र च अनेकानि येपि राज्यस्य कृते आवश्यकानि तत्त्वानि सन्ति, तेषां कीदृशी अवस्था आसीत् सा अवस्था अत्र मया प्रदर्शिता। अथ च तेन सार्धम् आधुनिककाले अस्मिन् समये तस्य का उपादेयता वर्तते सापि तत्र निर्दिष्टा अस्ति। तदा करिष्ये। सनातनसंस्कृतौ पर्यावरणस्य अवधारणाः तत्र दृष्टिः वर्तते। अस्माकं ये ऋषिमुनयः सन्ति ते केन माध्यमेन पर्यावरणस्य मलिनता वर्तते, वायुप्रदूषणं, जलप्रदूषणं, भूमिप्रदूषणं, तस्य समाधानम् अस्माकं ग्रन्थे कथं तस्मिन् उपरि। शास्त्रीयसङ्गीतस्य सामवेदेन सह सम्बन्धः इति भारतीयशास्त्रीयसङ्गीतः तस्य उपादान सामवेदादेव अस्ति इति विषये अहं प्रस्तुतयामि। धन्यवादाः। अत्र भवन्तः सर्वे संस्कृतस्थितिम् अत्र ज्ञापितवन्तः। मन्ये शोधपत्रादीनां प्रस्तुति पुरस्सरम् अन्येपि ये उपस्थिताः भवेयुः ते सर्वेपि कृतकृत्याः तत्र अनुभवेयुः। तावत् अहं दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः
काठमाण्डुनगरतः DD न्यूज़ एते तदर्थम्। भारते शास्त्रार्थपरम्परा अतिप्राचीना उन्नता च आसीत्। आचार्यैः सह आचार्याः उपाध्यायाः वा शास्त्रार्थसभासु उपस्थिताः भवन्ति स्म। तासां सहभागितायाः प्रमाणानि अपि वैदिकसाहित्ये प्राप्यन्ते। यद्यपि शास्त्रार्थक्रमे कालान्तरे महिलानां सहभागितायां न्यूनता आगता, परं भारतस्य विदुष्यः शास्त्रार्थपरम्पराम् एतां पुनरुज्जीविताम् अकुर्वन्। अन्ताराष्ट्रियमञ्चे तावत् प्रथमवारं नेपालदेशे आयोजिते 19 विश्वसंस्कृतसम्मेलने विदुषीणां शास्त्रार्थसभा आयोजितं गता। एतस्यां वाक्यार्थसभायां युवविदुष्यः व्याकरणदर्शनसाहित्यशास्त्रविषयकान् सिद्धान्तान् उपस्थापितवत्यः। भवन्तः अपि शृण्वन्तु शास्त्रार्थक्रमम् एतम्। उभौ पक्षौ दृश्यते। यथोद्देश्यं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषम् इति उभयत्रापि तपरकरणम् ऐजर्थमेव भवति इति कृत्वा कौस्तुभकारस्य मतं नागेशेन खण्डयित्वा तथा पदैकवाक्यतया अन्वयं कृत्वा अस्य सूत्रस्य उपस्थितिः साधिता। अयः पदम् अत्र क्षीरार्थे प्रयुक्तम् इति तात्पर्यनिर्णयरूपा एव एकार्थमात्र उपस्थितिः काचित् द्वितीया उपस्थितिः जायते। तदुत्तरं शाब्दबोधे तस्य अर्थस्य अन्वयः इति प्रक्रिया। उत्तराखण्ड हिमाचल प्रदेशयोः अद्य वृष्टिः न्यूनतां गच्छेत् इति अनुमानमस्ति। तावत् ऋतुविभागेन बिहार झारखण्डोत्तरप्रदेश पञ्जाब हरियाणा मध्यप्रदेशेषु नारङ्गवर्णीया सञ्चेतना प्रख्यापिता अस्ति। अपरत्र ऋतुविभागेन संसूचितं यत् उत्तरपश्चिमवर्तिनि भारते आगामि 5 दिवसेषु प्रावृट् सक्रिया भवेत् इति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।